नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघुकथाकाव्यस्य अष्टादशकथायाः विषये आलोचनां कुर्मः। एतस्याः अष्टादशकथायाः शीर्षकस्य नाम भवति लोभस्य दुष्परिणामाः। तर्हि आगच्छन्तु एतस्मिन् विषये आलोचनां कुर्मः। एकदा लक्ष्मीनारायणयोः मध्ये सम्भाषणमभवत्। लक्ष्मीः उक्तवती, भोः जगदाधार, अस्मिन् संसारे मम यावत्यः पूजाः भवन्ति तावत्यः पूजाः तव न भवन्ति इति। नारायणः अवोचत्, तर्हि परीक्षां कृत्वा पश्यावः। नारायणः स्ववेषं परिवर्त्य एकस्य साधुवेषं धृत्वा एकस्य धनिकस्य गृहं प्रति अगच्छत्। धनिकः तस्य स्वागतं कृत्वा भोजनाय न्यवेदयत्। धार्मिकभावनायां धनिकः आसीत् इति कृत्वा साधुः भोजनार्थमङ्गीकृतवान्। धनिकः अवोचत्, भोः साधोः, भवान् अत्र तिष्ठति चेत् प्रवचनं श्रोतुं सौभाग्यं प्राप्स्यामि इति। धनिकस्य वाणीं श्रुत्वा साधुः अकथयत्, वत्स पश्यतु, अहं केवलम् एकेन क्षणेन अत्र स्थास्यामि। अहं यत्र तिष्ठामि तद्गृहं प्रति कोऽपि अथवा कापि नागमिष्यति। गृहस्य द्वारं कोऽपि नैव उद्घाटनं करिष्यति, न वा कोऽपि शब्दं करिष्यति। एतत् श्रुत्वा धनिकः सर्तेन समये गन्तुं प्रस्तुतोऽभूत्। एतत् परं यज्ञप्रवचनमारब्धमभवत्। चतस्रुषु दिक्षु साधोः ख्यातिः व्यापृता प्रचारिता च अभूत्। जनाः श्रद्धया तस्य दर्शनं कर्तुम् अगमन्। केषुचित् दिवसेषु अतीतेषु सत्सु लक्ष्मीः तपस्विनी रूपेण तस्य धनिकस्य गृहं प्रति आगच्छत्। धनिकः तां दृष्ट्वा नमस्कृतवान्। तृषायाः निवारणाय लक्ष्मीः जलं याचितवती। धनिकः स्वपत्नीमाहूय जलं दातुम् अवोचत्। पत्नी अपि एकेन लोहचषकेन जलमानीय दत्तवती। यदा लोहचषकं सा धृतवती लक्ष्मीः, स एव चषकः तत्क्षणे सुवर्णचषकरूपेण परिणतोऽभूत्। एतद् दृष्ट्वा धनिकस्य पत्नी स्वमनसि अचिन्तयत्, यदि इयं तपस्विनी
अस्माकं गृहे स्थास्यति तर्हि आवाम् इत्युक्ते धनिकपत्नी धनिकौ च कोटिसौ भविष्यावः। तस्मात् धनिकस्य पत्नी उक्तवती त्वम् अस्माकं गृहे तिष्ठ इति। तदा तपस्विनी अवदत् युवयोः गृहे कति प्रकोष्ठाः सन्ति? धनिकस्य पत्नी उक्तवती प्रकोष्ठद्वयमस्ति। यत्र त्वं स्थातुमिच्छसि तत्र तिष्ठ। अस्मिन् गृहे तव अधिकारोऽस्ति। तपस्विनी उक्तवती मां प्रकोष्ठं दर्शयताम् इति। प्रकोष्ठः दर्शनावसरे तपस्विनी दृष्टवती यत् एकः प्रकोष्ठः पिहितः अस्ति। तदनु तपस्विनी पृष्टवती पिहितप्रकोष्ठे कः तिष्ठति इति। धनिकस्य पत्नी अवदत् एकः साधुः तिष्ठति इति। तत्पश्चात् तपस्विनी उक्तवती अहमस्मिन् प्रकोष्ठे स्थास्यामि। धनिकः उत्तरितवान् त्वम् अन्यप्रकोष्ठं चिनुहि। किमिति चेत् अस्मिन् प्रकोष्ठे एकः साधुः तिष्ठति खलु। लक्ष्मीः उत्तरितवती यदि अहं स्थास्यामि तर्हि अस्मिन् प्रकोष्ठे एव स्थास्यामि, नो चेत् इतः निर्वर्तिष्ये इति। धनिकः लक्ष्मीं नमस्कृत्य अकथयत् अहं प्रागेव अवदम् साधूं प्रकोष्ठोऽयं त्वदीयः इति। अतः अयं प्रकोष्ठः साधवे इति। एतच्छ्रुत्वा लक्ष्मीः अवोचत् आदौ तत्साधूम् इतः निष्कासयताम्, नो चेत् इतः अहं गमिष्यामि इति। धनिकस्य पत्नी अवदत् त्वं यथैव कथयिष्यसि आवां तथैव करिष्यावः। तदनु शनैः धनिकः धनिकपत्नी च गत्वा द्वारं खट् खट् इति शब्दं कृतवन्तौ। अन्तःस्थः साधुः कोपेन अभणत् कः द्वारस्य कवाटम् अथवा कपाटं खट् खट् इति शब्दं करोति। तौ उक्तवन्तौ इयं देवी अत्र स्थातुमिच्छति। अस्मात् युवाम् इत्युक्ते साधु देवी च अत्र साधुः तिष्ठतः साधुः उक्तवान् अहमत्र क्षणमपि कालं स्थातुं नेच्छामि। एवमुक्त्वा साधुः ततः निर्गतवान्। धनिकः धनिकपत्नी च चिन्तितवन्तौ यदि इयं देवी अत्र स्थास्यति तर्हि आवां प्रचुरं धनं प्राप्नुवः। अन्यं कमपि साधुं तस्मिन् गृहे
स्थापयिष्यावः इति। लक्ष्मीः केवलं तयोः गृहे पञ्चनिमेषात्मककालम् उषित्वा पलायितवती। धनिकः धनिकपत्नी च लक्ष्मीं पृष्टवन्तौ, भोः त्वं किमर्थं गच्छसि? लक्ष्मीः उत्तरयत्, मम सुवर्णचषकं दृष्ट्वा साधूं निष्कासितवन्तौ श्वः मदपेक्षया अपर कोऽपि प्रभावशाली धनिकजनः आगमिष्यति चेत् तदा मामपि निष्कासयिष्यथः इति। इत्थमुक्त्वा लक्ष्मीः ततः पलायितवती। शिक्षा अतिलोभः न कर्तव्यः। अद्य एतावत्पर्यन्तम् एतस्याः 18 कथायाः विषये वयम् आलोचनां कृतवन्तः। श्वः 29 कथायाः विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।